बोले श्री देवाई छत्रपति त्रिलोकीनाथ प्रथम तीर्थंकर मुनिनायक श्री आदि प्रभु आदिनाथ भगवान की जय। 1008 श्री पार्श्वनाथ भगवान की जय। 1008 श्री चंद्र प्रभु भगवान की जय। हे देवाई देव छत्रपति त्रिलोकीनाथ प्रथम तीर्थंकर मुनिनायक श्री आदिनाथ भगवान, आज फाल्गुन कृष्ण छठ सोमवार के दिन परम पूज्य आचार्य गुरु श्री निर्भय सागर जी महाराज के आशीर्वाद से आपको सामने धारण करते हुए विनती करते हैं, हे प्रभु वैश्विक महामारी से सब जीव को विलापन करे, सब जीव को सर्वलापन करे, सब जीव को सुख संपत्ति प्रदान करे। यही भावना के साथ आज की शांति धारा पुण्याधिक परिवार से सोनल बेन श्वास लाभ हेतु अमिता बेन जयंतीलाल वखाड़िया परिवार से समस्त वखाड़िया परिवार से रोहित ना जन्म दिवस निमित्ते जिनल रोहित यूएसए हस्ते ट्रेन समस्त सपरिवार से शांतिधारा देखने वाले, शांतिधारा सुनने वाले, शांतिधारा करने वाले सभी लोग पुण्यार्जन करें। यही भावना के साथ बोले देवादेव गजानन श्री आदिनाथ भगवान की जय। देवादेव गजानन श्री चौबीस भगवान की जय। देवादेव गजानन श्री शांतिनाथ भगवान की जय। ओम नमः सिद्धेभ्य, ओम नमः सिद्धेभ्य, ओम नमः सिद्धेभ्य। श्री गीताय नमः। ओम नमो हरते भगवते श्रीमते श्री पार्श्वतीर्थंकराय श्री आदिनाथ तीर्थंकराय द्वादश प्रसिद्धाय शुक्लध्यान पवित्राय सर्वज्ञाय स्वयंभूये सिद्धाय बुद्धाय परमात्मने सुखाय त्रैलोक्यमय व्याप्ताय संसार चक्र परिबद्धाय अनंत दर्शनाय अनंत ज्ञानाय अनंत वीर्याय अनंत सुखाय सिद्धाय बुद्धाय कलोमस्कराय सत्य ज्ञानाय सत्य ब्रह्मणे गणे निदामनिताय ऋषिहरिका साक्षिका प्रमुख शत्रु सर्वोत्सव विनाशनाय घातिकर्म विनाशनाय अघातिकर्म विनाशनाय अपायमस्माकं चिदचिदाय चिदचिदाय अतिकामं चिदचिदाय प्रतिकामं चिदचिदाय क्रोधं चिदचिदाय अग्निं चिदचिदाय सर्वशत्रुं चिदचिदाय सर्वोत्सर्गं चिदचिदाय सर्वविघ्नं चिदचिदाय सर्वभयं चिदचिदाय स्वराजभयं चिदचिदाय स्वचौर्भयं चिदचिदाय स्वदुष्भयं चिदचिदाय समृद्धभयं चिदचिदाय परमात्मचक्रभयं चिदचिदाय स्वकर्मन्त्रं चिदचिदाय स्वशूलरोगं चिदचिदाय स्वक्षयरोगं चिदचिदाय स्वकुष्ठरोगं चिदचिदाय स्वगुरुरोगं चिदचिदाय स्वनर्माणिं चिदचिदाय स्वचर्माणिं चिदचिदाय स्वगजमाणिं चिदचिदाय स्वरोषमाणिं चिदचिदाय स्वगोमाणिं चिदचिदाय स्वमहिषमाणिं चिदचिदाय स्वधान्यमाणिं चिदचिदाय स्ववृक्षमाणिं चिदचिदाय स्वगुल्माणिं चिदचिदाय स्वपत्रमाणिं चिदचिदाय स्वपुष्पमाणिं चिदचिदाय स्वफलमाणिं चिदचिदाय स्वराष्ट्रमाणिं चिदचिदाय स्वदेशमाणिं चिदचिदाय स्ववीशमाणिं चिदचिदाय स्वविकालदाटिनी भयं चिदचिदाय सर्वेदीयं चिदचिदाय सर्वमोनीयं चिदचिदाय सर्वकर्माष्टकं चिदचिदाय। सुदर्शन महाराज चक्रेकं तेजो बल सौरवीर्य शान्तिं कुरु गुरु सजनानन्दं कुरु गुरु सौर्यानन्दं कुरु गुरु गोकुलानन्दं कुरु गुरु स्वग्रामनगर केतकरवर्तमन्तनं पट्टं शवानन्दं कुरु गुरु स्वलोकानन्दं कुरु गुरु स्वदेशानन्दं कुरु गुरु स्वयजमानानन्दं कुरु गुरु स्वरं दुःखं मनन दह पचोच कुटुकुट सिगं सिगं यस्वं श्लोकसु व्याधिवसमजितं अभिक्षेमार्ग स्वस्ति सुजते। वैश्विक महामारी संकट निवारणार्थ सर्व संकटराय भारतवर्षમાં જજમુનિ મહારાજના સંઘ વિરાજમાન છે તેમના પાવન ચરણોમાં મનોવચન કાયદી વારંવાર નમોસ્તુ નમોસ્તુ નમોસ્તુ। ઉમતા નગરે અતિશય ક્ષેત્ર દેવાય દેવે ગજાનન શ્રી આદિનાથ દિગંબર મંદિરે સાક્ષાત વિરાજમાન પરમ પૂજ્યાચાર્ય ગુરુદેવ સ્વામી निर्भय सागर जी महाराज के पावन चरणों में मनोवचन काय से वारंवार नमोस्तु नमोस्तु नमोस्तु। समस्त मुनि संज्ञा श्वास लाभ हेतु समस्त मुनि संज्ञा हाथ चरण लाभ हेतु शांतिधारा पुण्यार्थी परिवार से सोनल बेगना श्वास लाभ हेतु अमिताबेन जयंतीलाल वखाड़िया परिवार से समस्त वखाड़िया परिवार से श्रीमान रोहित भाई ना जन्म दिवस निमित्ते जिनल रोहित यूएसए हस्ते ग्रेन समस्त साह परिवार से शांतिधारा देखने वाले, शांतिधारा सुनने वाले, शांतिधारा करने वाले सकल दिगंबर जैन समाज से सर्वेषां शांतिरस्तु सदास्तु पुष्टिरस्तु सदास्तु पुष्टिरस्तु सदास्तु शांतिरस्तु सदास्तु कल्याणमस्तु सदास्तु सुखमस्तु सदास्तु नित्यमारोग्यमस्तु सदास्तु दीर्घायुरस्तु सदास्तु विजयोस्तु सदास्तु। मुक्तिरस्तु सदास्तु, भक्तिरस्तु सदास्तु, अस्माकं कलोनगरे समृद्धिरस्तु सदास्तु, कुलगोत्र धनं धान्यं सदास्तु, चतुर्वास मुनिनाथ पद्मनाथ पुष्पनाथ शीतलनाथ मुनिशुद्धनाथ देवीनाथ पासनाथ आदिनाथ स्वामीनाथ मायुस्वामी नमः। इत्तनेन मन्त्रेण प्रसाद्यते गन्धर्वधारावसनम्। ओम ह्रीं श्रीमन्तमगन्धं कृपासनं स्वादिमाय पर्यन्तं परं देवं अजनादे जमुनि केदारखण्डे भारत देशे गुजरात प्रान्ते कलोल नाम नगरे अतिशय क्षेत्रे देवाय देवी गजासी आदिनाथ मंदिरे मासामासे श्रेष्ठ मासे फाल्गुन मासे कृष्णपक्षे छठने सोमवार सुदिने पुण्यानिकानां सहस्राधिकानां सकल कर्मक्षयार्थं जलधाराशय शान्तिदातमिति स्वाहा। ओम ह्रीं जग शान्तिकराय श्री शान्तिनाथाय नमः। सर्वत्र शान्ति गुरु गुरु स्वाहा। ओम ह्रीं जग शान्तिकराय श्री शान्तिनाथाय नमः। सर्वत्र शान्ति गुरु गुरु स्वाहा। ओम ह्रीं जग शान्तिकराय श्री शान्तिनाथाय नमः। सर्वत्र शान्ति गुरु गुरु स्वाहा। ओम ह्रीं जग शान्तिकराय श्री शान्तिनाथाय नमः। सर्वत्र शान्ति गुरु गुरु स्वाहा। ओम ह्रीं जग शान्तिकराय श्री शान्तिनाथाय नमः। सर्वत्र शान्ति गुरु गुरु स्वाहा। ओम ह्रीं जग शान्तिकराय श्री शान्तिनाथाय नमः। सर्वत्र शान्ति गुरु गुरु स्वाहा। ओम ह्रीं जग शान्तिकराय श्री शान्तिनाथाय नमः। सर्वत्र शान्ति गुरु गुरु स्वाहा। ओम ह्रीं जग शान्तिकराय श्री शान्तिनाथाय नमः। सर्वत्र शान्ति गुरु गुरु स्वाहा। ओम ह्रीं जग शान्तिकराय श्री शान्तिनाथाय नमः। सर्वत्र शान्ति गुरु गुरु स्वाहा। सर्वत्र शान्ति गुरु गुरु स्वाहा। सर्वत्र शान्ति गुरु गुरु स्वाहा। सम्पूजितानां प्रतिपालकानां यतीन्द्र सामान्य तपोजनानां देशस्य दासस्य पुरस्य राज्ञं करोतु शान्तिं भगवान् दिनेन्द्रं करोतु शान्तिं भगवान् दिनेन्द्रं करोतु शान्तिं भगवान् दिनेन्द्र। बोले देवाय देवी गजानन श्री आदिनाथ भगवान की जय। 1000 श्री चौसिद्धंग भगवान की जय। 1000 श्री शांतिनाथ भगवान की जय। आदि के आनंद की जय।